ಮಹಾಲಕ್ಷ್ಮಿಯ ಆರತಿಗಳಲ್ಲಿ ಸುಂದರವಾದ ಒಂದು ಆರತಿ ಇವತ್ತು ಶುಕ್ರವಾರ ವರಮಹಾಲಕ್ಷ್ಮಿಗೆ ಐದನು ಎತ್ತಿ ಕೊಡುವಳು ಮುತ್ತೈದೇ ಲಕ್ಷ್ಮಿ. ನಿತ್ಯ ಸತ್ಯವಂತೆಗೆ ಕರುಣಿ ಕಟ್ಟಿ கருணை கட்டಾಣி முற்று ஐதனோஎத்தி கொடுவлу முத்தైதே लक्ष्मी நித்ய பூஜை பாசத்யவந்தேக கருணை கட்டಾಣி கருணை கட்டಾಣி अरिशिन कुङ्कुम कञ्चुक कडगगा करिमणि माङ्गल्या अरिशिन कुङ्कुम कञ्चुक कडगा करिमणि माङ्गल्या धनका कनका मुत्तूरत्ना वज्राैढूर्या धनकनकमूरत्न वज्रावैडूर्या मत् ऐदनु मुत्तै दे लक्ष्मी नित्य पूजिपा सत्यवते करुणी कट्टाणी करुणी कट्टाणि भङ्गवकलयुवरङ्गनायके आनन्दमाते लक्ष्मी भङ्गवकळयुवरङ्गनायके आनन्दमाते लक्ष्मी भ्रङ्गपुत्थली भवभयहारिणि मलााङ्गिहरिणी भ्रङ्गपुत्थली भवभयहारिणी मङ्गळाङ्गिहरिणी मु ऐदनु एकोडवळु मैदे लक्ष्मी नित्यपूजिपासत्यवते करुणी कट ा करुणी कट्टाणि आपद् बाधव शीनिवासना हृदय कमलोल सी हृदय कमल दोळ नेल सी शरणेन्दवरा सौभाग्यलक्ष्मी शरणेन्दवरा तलयकायुवा सौभाग्यलक्ष्मी मुत्तु ऐदनु मुत्तै दे लक्ष्मी सत्यवन्तेगे करुणी कट्टाणी

सीता श्रीलक्ष्मी शरणेन्दव तलय कायु सीता श्रीलक्ष्मी मत्ैदनु कोडुवळु मुत्तैदे लक्ष्मी नित्य नित्यपूजिपा सत्यवन्तेगे करुणी कट्टाणी करुणी कटाणी आपद बांधव हृदय कमल दोर्णलसि आपद बांधव भीमेश्वराना हृदय कमल दोर्णलसि शरणिन्दवरा तलेय कायुवा ಪಾರ್ವತಿ ಶ್ರೀಲಕ್ಷ್ಮೀ ಶರಣೆಂದವರ ತಲೆಯ ಕಾಯುವ ಪಾರ್ವತಿ ಶ್ರೀಲಕ್ಷ್ಮೀ ಮುತ್ತು ಐದನು ಎತ್ತಿ ಕೊಡುವಳು ಮುತ್ತೈದೆ ಲಕ್ಷ್ಮೀ ನಿತ್ಯ ಪೂಜಿಪಾಸತ್ಯವಂತೆಗೆ ಕರುಣಿ ಕಟ್ಟಾಣಿ करुनी कठानी करुनी कठानी